श्री सीतारामचन्द्राभ्यां नमः। श्रीमद् वाल्मीकीय रामायणम् उत्तरकाण्डम्। प्राप्तराज्यस्य रामस्य राक्षसानां वधे कृते आजग्मुर्मुनयः सर्वे राघवं प्रतिनन्दितुम्। कौशिको अथ यवक्रीतो कार्यो गालव एव च। कण्वो मेधातिथे पुत्रः पूर्वस्यां दिशि येषिताः। स्वस्त्यात्रेयश्च भगवान्नमुचिः प्रमुचिस्तथा। अगस्त्यो अत्रिश्च भगवान् सुमुखो विमुखस्तथा। आजग्मुस्ते सहागस्त्या येषिता दक्षिणां दिशम्। नशङ्गुं कवशो धौम्यः कौसेयश्च महान् रसिः। ते अप्याजग्मुः सशिष्या वै येषिताः पश्चिमां दिशम्। वसिष्ठः कश्यपो अथात्रिर्विश्वामित्रः स गौतमः। जमदग्निर्भरद्वाजस्ते अपि सप्तर्षयस्तथा। उदीच्यां दिशि सौप्तैते नित्यमेव निवासिनः। सम्प्राप्यैते महात्मानो राघवस्य निवेशनम्। विशिष्टिताः प्रतिहारार्थं हुताशन समप्रभाः। वेदाङ्गविदुषो नानाशास्त्रविशारदाः। द्वास्थं प्रोवाच धर्मात्मा अगस्त्यो मुनिसत्तमः। निवेद्यतां दाशरथिर्षयो वयमागताः। प्रतिहारस्ततस्तूर्णमगस्त्यवचनाद्रुतं। समीपं राघवस्याशु प्रविवेश महात्मनः। नयेङ्गितज्ञः शतप्रतो दक्षो धैर्यसमन्वितः। स रामं दृश्य सहसा पूर्णचन्द्रसमद्युतिम्। अगस्त्यं कथयामास सम्प्राप्तमृषिसत्तमम्। श्रुत्वा प्राप्तान् मुनिस्तांस्तु वालशूरसमप्रधान्। प्रत्युवाच ततो दास्तं प्रवेशय यथा सुखम्। दृष्ट्वा प्राप्तान् मुनिस्तांस्तु प्रत्युत्थाय कृताञ्जलिः। पाद्यार्घ्यादिभिरानर्च गां निवेद्य च सादरम्। रामो अभिवाद्य प्रयत आसनान्यादिदेशः। तेषु काञ्चन चित्रेषु महत्सु च वरेषु च। कुशान्तर्धानदत्तेषु मृगचर्मयुतेषु च। यथार्हमुपविष्टास्ते आसनेष्वसिपुङ्गवाः। रामेण कुशलं पृष्टाः सशिष्याः पुरोगमाः। महर्षयो वेदविदो रामं वचनं ब्रुवन्।
कुशलं नो महाबाहो सर्वत्र रघुनन्दन। त्वां तु दृष्ट्या कुशलिनं पश्यामो हतशात्रवम्। दृष्ट्या त्वया हतो राजन् रावणो लोकरावणः। नहि भारः सते राम रावणः पुत्रपौत्रवान्। सधनुस्त्वं हि लोकांस्त्रीन् विजयेथा न संशयः। दृष्ट्या त्वया हतो राम रावणो राक्षसेश्वरः। दृष्ट्या विजयिनं त्वाद्य पश्यामः सह सीतया। लक्ष्मणेन च धर्मात्मन् भ्रात्रा तद्धितकारिणा। मातृभिर्भ्रातृसहितं पश्यामो अद्य वयं नृप। दृष्ट्या प्रहस्तो विकटो विरूपाक्षो महोदरः। अकम्पनश्च दुर्धर्षो निहतास्ते निशाचरः। यस्य प्रमाणात् विपुलं प्रमाणं नेह विद्यते। दृष्ट्या ते समरे राम कुम्भकर्णो निपातितः। त्रिशिराश्चातिकायस्य देवान्तक नरान्तकौ। दृष्ट्या ते निहता राम महावीर्या निशाचराः। कुम्भश्चैव निकुम्भश्च राक्षसो भीमदर्शनौ। दृष्ट्या तौ निहतौ राम कुम्भकर्णसुतौ मृधे। युद्धोन्मत्तस्य कालान्तक यमोपमो। यज्ञकोपस्य बलवान् धूम्राक्षो नाम राक्षसः। कुर्वन्तः कदनं घोरमेते शास्त्रास्त्रपारगाः। अन्तकप्रतिमैर्बाणैर्दृष्ट्या विनिहतास्त्वया। दृष्ट्या तं राक्षसेन्द्रेण द्वन्द्वयुद्धमुपागतः। देवतानामवध्येन विजयं प्राप्तवानसि। सङ्केतस्य न किञ्चित् रावणस्य पराभवः। द्वन्द्वयुद्धमनुप्राप्तो दृष्ट्या ते रावणैर्हतः। दृष्ट्या तस्य महाबाहो कालस्यैवाभिधावतः। मुक्तः सुररिपुर्वीरप्राप्तस्य विजयस्त्वया। अभिनन्दाम ते सर्वे संश्रुतेन्द्रजितो वधम्। अवध्यः सर्वभूतानां महामायाधरो युधि। विस्मयस्त्वेष चास्माकं तं श्रुत्वेन्द्रजितं हतम्। एते चान्ये च बहवो राक्षसाः कामरूपिणः। दृष्ट्या त्वया हता वीरा रघूणां कुलवर्धन। दत्त्वा पुण्यामिमां वीरसौम्यां भयदक्षिणां। दृष्ट्या वर्धसी काकुत्स्थ जयेनामित्रकर्षण। श्रुत्वा तु वचनं तेषां मुनीनां भावितात्मनां। विस्मयं परमं गत्वा रामः प्राञ्जलिर्ब्रवीत्।
भगवन्तः कुम्भकर्णं रावणं च निशाचरम् अतिक्रम्य महावीर्यो किं प्रशंसत रावणम् महोदरं प्रहस्तं च विरूपाक्षं च राक्षसं मत्तोन्मत्तौ च दुर्धर्षौ देवान्तकनरान्तको अतिक्रम्य महावीरान् किं प्रशंसत रावणिम् अतिकायं त्रिशिरसं धूम्राक्षं च निशाचरम् अतिक्रम्य महावीर्यान् किं प्रशंसत रावणिम् कीदृशो वै प्रभावो अस्य किं बलं कः पराक्रमः केन वा कारणेनैष रावणात् दतिरिच्यते शक्यं यदि मया श्रोतुं न खल्वाज्ञापयामि वः यदि गुह्यं न चेत् वक्तुं श्रोतुमिच्छामि कथ्यताम् शक्रो अपि विजितस्तेन कथं लब्धवरश्च सः कथं च बलवान् पुत्रो न पिता तस्य रावणः कथं पितुश्चाप्यधिको महाहवे शक्रस्य जेता हि कथं स राक्षसः वरांश्च लब्धाः कथयस्व मे अद्य तत्प्रक्षश्चाप्यास्य मुनीन्द्र सर्वम् इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे प्रथमः सर्गः। द्वितीयः सर्गः। तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः कुम्भयो निर्महातेजा वाक्यमेतदुवाचः शृणु राम तथा वृत्तं तस्य तेजो बलं महत् जघान शत्रून् येनासो न च वध्यः सशत्रुभिः तावत्ते रावणस्येदं कुलं जन्म च राघव वरप्रदानं च तथा तस्मै दत्तं ब्रवीमि ते पुरा कृतयुगे राम प्रजापतिसुतः प्रभुः पुलस्त्यो नाम महर्षिः साक्षादेव पितामहः नानुकीर्त्या गुणास्तस्य धर्मतः शीलतस्तथा प्रजापतेः पुत्र इति वक्तुं शक्यं हि नामतः प्रजापतिश्रुतत्वेन देवानां वल्लभो हि सः इष्टं सर्वस्य लोकस्य गुणैः शुभ्रैर्महामतिः स तु धर्मप्रसङ्गेन मेरोः पार्श्वे महागिरेः तृणबिन्ध्वाश्रमं गत्वाप्यवसन्मुनिपुङ्गवः तपस्तेऽपि स धर्मात्मा स्वाध्यायनियतेन्द्रियः गत्वा आश्रमपदं तस्य विघ्नं कुर्वन्ति कन्यका ऋषिपन्नगकन्याश्च राजर्षिस्तनयाश्च याः क्रीडन्त्यो अप्सरश्चैव तं देशमुपपेदिरे
सर्वतुषुपभोग्यत्वात् रम्यत्वात् काननस्य च नित्यशस्तास्तु तं देशं गत्वा क्रीडन्ति कन्यकाः देशस्य रमणीयत्वात् पुलस्त्यो यत्र सदयः गायन्त्यो वादयन्त्यश्च लासयन्त्यस्तथैव च मुनिस्तपस्विनस्तस्य विघ्नं चक्रुरनिन्दिताः अथं रुष्टो महातेजा व्याजहार महामुनिः या मे दर्शनमागच्छेत् सा गर्भं धारयिष्यति तास्तु सर्वाः प्रतिश्रुत्य तस्य वाक्यं महात्मनः ब्रह्मशापभयात् भीतास्तं देशं नोपचक्रमुः तृणबिन्दोस्तु राजर्षिस्तनया न शृणोति तत् गत्वा आश्रमपदं तत्र विचचार सुनिर्भया न चापश्यच्च सा तत्र काञ्चिदभ्यागतां सखीम् तस्मिन् काले महातेजाः प्राजापत्यो महान् ऋषिः स्वाध्यायं करोत् तत्र तपसा भावितः स्वयं सा तु वेदश्रुतिं श्रुत्वा दृष्ट्वा वै तपसो निधिम् अभवत् पाण्डुदेहा सुव्यञ्जितशरीरजा बभूव समुद्विग्रा दृष्ट्वा तत्तोषमात्मनः इदं मे किन्त्विति ज्ञात्वा पितुर्गत्वा आश्रमे स्थिता तां तु दृष्ट्वा तथा भूतां तृणबिन्दुर्ताब्रवीत् किं त्वमेतत्सदृशं धारयस्यात्मनो वपुः सा तु कृत्वाञ्जलिं दीना कन्योवाच तपोधनं न जाने कारणं तात येन मे रूपमीदृशं किं तु पूर्वं गतास्मेका महर्षिर्भावितात्मनः पुलस्त्यस्याश्रमं दिव्यमन्वेष्टुं स्वसखीजनं न च पश्याम्यहं तत्र काञ्चिदभ्यागतां सखीं रूपस्य तु विपर्यासं दृष्ट्वा त्रासादिह आगता तृणबिन्दुस्तु राजर्षिस्तपसा द्योतिप्रभः ध्यानं विवेश तच्चापि अपश्य दृशिकर्मजम् स तु विज्ञाय तं शापं महर्षिर्भावितात्मनः गृहीत्वा तनयां गत्वा पुलस्त्यमिदं ब्रवीत् भगवंस्तनयां मे त्वं गुणैः स्वैरेव भूषितां भिक्षां प्रतिगृहाणे मां महर्षे स्वयमुद्यतां तपश्चरणयुक्तस्य
तपश्चरणयुक्तस्य श्रम्यमाणेन्द्रियस्य ते शुश्रूषणपरा नित्यं भविष्यति न संशयः। तं ब्रुवाणं तु तद्वाक्यं राजर्षिं धार्मिकं तदा जिघ्रचुरब्रवीत् कन्यां बाणमित्येव सद्विजः। दत्त्वा तु तनयां राजा स्वमाश्रमपदं गतः। सापि तत्रावसत्कन्या तोषयन्ती पतिं गुणैः। तस्यास्तु शीलव्रताभ्यां तुतोष मुनिपुङ्गवः। प्रीतः स तु महातेजा वाक्यमेतदुवाचः। परितुष्टोऽस्मि शुश्रोणिगुणानां सम्पदा भृशं। तस्माद्देवि ददाम्यद्य पुत्रमात्मसमं तव। उभयोर्वशकर्तारं पौलस्त्य इति विश्रुतम्। यस्मात्तु विश्रुतो वेदस्त्वयेहाद्ययतो मम। तस्मात् स विश्रवा नाम भविष्यति न संशयः। एवमुक्त्वा तु सा देवी प्रहस्तेनान्तरात्मना। अचिरेणैव कालेनासूतविश्रवसंसुतं। त्रिषु लोकेषु विख्यातं यशोधर्मसमन्वितम्। श्रुतिमान् समदर्शी च व्रताचाररतस्तथा। पितेव तपसा युक्तो ह्यभवद्विश्रवा मुनिः। इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे 2 सर्गः। तृतीयः सर्गः। अथ पुत्रः पुलस्तस्य विश्रवा मुनिपुङ्गवः। अचिरेणैव कालेन पितेव तपसि स्थितः। सत्यवान् शीलवान् दान्तः स्वाध्यायनिरतः शुचिः। सर्वभोगेषु संसक्तो नित्यं धर्मपरायणः। ज्ञात्वा तस्य तु तद्व्रतं भरद्वाजो महामुनिः। ददौ विश्रवसे भार्या स्वसुतां देववर्णिनीं। प्रतिगृह्य धर्मेण भरद्वाजसुतां तदा। प्रजान्वेषिकया बुद्ध्या श्रेयो ह्यस्य विचिन्तयन्। मुदा परमया युक्तो विश्रवा मुनिपुङ्गवः। स तस्यां वीर्यसम्पन्नं पत्यं परमाद्भुतं जनयामास धर्मज्ञः सर्वैर्ब्रह्मगुणैर्वृतं। तस्मिन् जाते तु संहृष्टः स बभूव पितामहः। दृष्ट्वा श्रेयस्करीं बुद्धिं धनाध्यक्षो भविष्यति। नाम चास्याकरोत् प्रीतः सार्धं देवर्षिभिस्तथा।
यस्माद्विश्रवसो अपत्यं सादृश्याद्विश्रवा इव तस्मात् वैश्रवणो नाम भविष्यत्येष विश्रुतः स तु वैश्रवणस्तत्र तपोवनगतस्तदा अवर्धताहुतिहुतो महातेजा यथा नलः तस्याश्रमपदस्थस्य पुत्तिर्यज्ञे महात्मनः चरिष्ये परमं धर्मं धर्मो हि परमागतिः स तु वर्षसहस्राणि तपस्तप्त्वा महावनि यन्त्रितो नियमैरुगैश्चकार सुमहत्तपः पुणे वर्षसहस्रान्ते तं विधिमकल्पयत् जलासी मरुताहारो निराहारस्तथैव च एवं वर्षसहस्राणि जग्मुस्तान्येकवर्षवत् अथ प्रीतो महातेजाः सेन्द्रैः सुरगणैः सह गत्वा तस्याश्रमपदं ब्रह्मेतं वाक्यं ब्रवीत् परितुष्टोऽस्मि ते वत्स कर्मणानेन सुव्रत वरं वृणीष्व भद्रं ते वरार्हस्त्वं महामते अथाब्रवीद् वैश्रवणः पितामहमुपस्थितम् भगवन् लोकपालस्पारत्वमिच्छेयं लोकरक्षणम् अथाब्रवीद् वैश्रवणं परितुष्टेन चेतसा ब्रह्मासुरगणैः सार्धं बाढमित्येव हृष्टवत् अहं वै लोकपालानां चतुर्थं स्त्रष्टुमुद्यतः यमीन्द्रवरुणानां च पदं यत्तव चेप्सितं तत्गच्छ बत धर्मज्ञ निधि सत्त्वमवाप्नुहि सक्राम्बुपयमानां च चतुर्थस्त्वं भविष्यसि एतच्च पुष्पकं नाम विमानं सूर्यसन्निभं प्रतिगृह्णीष्व यानार्थं त्रिदशैः समतां व्रज स्वस्ति ते अस्तु गमिष्यामः सर्व एव यथागतं कृत्या वयं दत्त्वा तव वरद्वयम् इत्युक्त्वा स गतो ब्रह्मा स्वस्थानं त्रिदशैः सह गतेषु ब्रह्मपूर्वेषु देवेष्वथ नभस्थलं धनेशः पितरं प्राह प्राञ्जलिः प्रयतात्मवान् भगवन् लब्धवानस्मि वरमिष्टं पितामहात् निवासनं न मे देवो विदधे स प्रजापतिः तं पश्य भगवन् कञ्चिन्निवासं साधु मे प्रभो न च पीडा भवेद्यत्र प्राणिनो यस्य कस्यचित् एवमुक्तस्तु पुत्रेण विश्रवा मुनिपुङ्गवः वचनं प्राह धर्मज्ञ श्रूयतामिति सत्तमा दक्षिणस्यो दधेस्त्येवमुक्त्वा
तीरे त्रिकुटो नाम पर्वतः तस्याग्रे तु विशाला सा महेन्द्रस्य पुरी यथा लङ्का नाम पुरी रम्या निर्मिता विश्वकर्मणा राक्षसानां निवसार्थं यथेन्द्रस्यामरावती तत्र त्वं वसभद्रं ते लङ्कायां नात्र संशयः हेमप्राकारपरिखायन्त्रशस्त्रसमावृता रमणीया पुरी सा हि रुक्मवैदूर्यतोरणा राक्षसैः सा परित्यक्ता पुरा विष्णुभयार्दितैः शून्या रक्षोगणैः सर्वैरसरसातलतलं गतैः शून्या सम्प्रति लङ्का सा प्रभुस्तस्या न विद्यते स्वतं तत्र निवासाय गच्छ पुत्र यथा सुखम् निर्दोषस्तत्र ते वासो न बाधस्तत्र कस्यचित् एतच्छ्रुत्वा स धर्मात्मा धर्मिष्ठं वचनं पितुः निवासयामास तदा लङ्का पर्वतमूर्धनि नैऋतानां सहस्रैस्तु सृष्टैः प्रमुदितैः सदा अचिरेणैव कालेन सम्पूर्णा तस्य शासनात् स तु तत्रावसत्प्रीतो धर्मात्मा नैरृतर्षभः समुद्रपरिखायां स लङ्कायां विश्रवात्मजः काले काले तु धर्मात्मा पुष्पकीर्णधनेश्वरः अभ्यागच्छत् विनीतात्मा पितरं मातरं च हि सदैव गणैरभीष्टुत् स्तथाप्सरो नृत्यभूषितालयः गर्भस्थिभिः सूर्य इवावभासयन् पितुः समीपं प्रययौ सवित्तपः। इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे तृतीयः सर्गः। ॐ चतुर्थः सर्गः। श्रुत्वा गतस्त्येरितं वाक्यं रामो विस्मयमागतः। श्रुत्वा गस्त्येरितं वाक्यं रामो विस्मयमागतः। कथमासीत् लङ्कायां सम्भवो रक्षसां पुरा। ततः शिरः कम्पयित्वा त्रेताग्निशमविग्रहम् तमगस्त्यं मुहुर्दृष्ट्वा विस्मयमानोऽभ्यभाषत्। भगवन् पूर्वमप्येषा लङ्का आसीत् पिशिताशिनां। श्रुत्वेदं भगवद्वाक्यं जातो मे विस्मयः परः।
पुलस्त्यवंसादुद्धूता राक्षसा इति नः श्रुतम्। इदानीमन्यतश्चापि सम्भवः कीर्तितस्त्वया रावणात् कुम्भकर्णाश्च प्रहस्ताद्विकटादपि। रावणस्य च पुत्रेभ्यः किं नु ते बलवत्तराः। क एषां पूर्वको ब्रह्मन् किं नाम च बलोत्कटः। अपराधं च कं प्राप्य विष्णुना द्राविताः कथम्। एतत् विस्तरतः सर्वं कथयस्व ममानघ। कुतूहलमिदं मह्यं नुदभानुर्यथा तमः। राघवस्य वचः श्रुत्वा संस्कारालङ्कृतं शुभम्। अथ विस्मयमानस्तमगस्त्यः प्राह राघवम्। प्रजापतिः पुरा सृष्ट्वा अपः सलिलसम्भवः। तासां गोपायने सत्त्वान् सृजत् पद्मसम्भवः। ते सत्त्वाः सत्त्वकर्तारं विनीत वदुपस्थिताः। किं कुर्म इत भाषन्तः क्षुत्पिपासाभयार्दिताः। प्रजापतिस्तु तान् सर्वान् प्रत्याह प्रहसन्निव। आभास्य वाचा यत्नेन रक्षध्वमिति मानद। रक्षाम इति तत्रान्यैर्यक्षाम इति चापरैः। भुक्षिता भुक्षितैरुक्तस्ततस्तानाः भूतकृत्। रक्षाम इति यैरुक्तं राक्षमास्ते भवन्तु वः। यक्षाम इति यैरुक्तं यक्षा एव भवन्तु वः। तत्र हेतिः प्रहेतिश्च भ्रातरौ राक्षसाधिपौ। मधुकैटभसङ्कासौ बभूव तुरन्दमौ। प्रहेतिर्धार्मिकस्तत्र तपोवनगतस्तदा। हेतिर्दारक्रियार्थे तु परं यत्नमथाकरोत्। सकालभगिनीं कन्यां भयां नाम महाभयाम्। उदावहदमेयात्मा स्वयमेव महामतिः। स तस्यां जनयामास हेति राक्षसपुङ्गवः। पुत्रं पुत्रवतां श्रेष्ठो विद्युत्केशमिति श्रुतम्। विद्युत्केशो हेति पुत्रः स दीप्तार्कसमप्रभः। व्यवर्धत महातेजास्तोयमध्य इवाम्बुजम्। स यदा यौवनं भद्रमनुप्राप्तो निशाचरः। ततो दारक्रियां तस्य कर्तुं व्यवसितः पिता। सन्ध्यादुहितरं सोऽथ सन्ध्यातुल्यां प्रभावतः। वरयामास पुत्रार्थं हेति राक्षसपुङ्गवः। अवश्यमेव दातव्या परस्मै सेति सन्ध्यया। चिन्तयित्वा सुता दत्ता विद्युत्केशाय राघव। सन्ध्यायास्तनयां लब्ध्वा विद्युत्केशो निशाचरः। रमते स तया सार्धं पौलोम्यामघवानिव। केनचित्
तत्कालीन रामसालकटङ्कटा घनराजिर्वाणवात् ततः सा राक्षसी गर्भं घनगर्भसमप्रभम् प्रसूता मन्दरं गत्वा गङ्गागर्भमिवाग्निजम् समुत्सृज्य तु सा गर्भं विद्युत्केशरतीर्थार्थिनी रेमे तु सार्धं पतिना विस्मृत्य सुतमात्मजम् उत्सृष्टस्तु तदा गर्भो घनसप्तमस्वनः तथोत्सृष्टः स तु शिशुः शरदर्कसमद्युतिः निधायास्ये स्वयं मुष्टिं रुरोध शनकैस्तदा ततो वृषभमास्थाय पार्वत्या सहितः शिवः वायुमार्गेण गच्छन् वै शुश्रावरुदितस्वनम् अपश्यदु मया सार्धं रुदन्तं राक्षसात्मजम् कारुण्यभावात् पार्वत्या भवस्त्रिपुरसूदनः तं राक्षसात्मजं चक्रे मातुरेव वयः समम् अमरं चैव तं कृत्वा महादेवो अक्षरोऽव्ययः पुरमाकाशगं प्रादात् पार्वत्याः प्रियकाम्यया उभयापि वरो दत्तो राक्षसीनां नृपात्मज सद्योपलब्धिर्गर्भस्य प्रसूतिः सद्य एव वयः प्राप्तिं मातुरेव वयः समम् ततः सुकेशो वरदानगर्वितः श्रियं प्रभो प्राप्य हरस्य पार्श्वतः चचार सर्वत्र महामतिः खगं पुरं प्राप्य पुरन्दरो यथा। इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे चतुर्थः सर्गः। श्री सीतारामचन्द्राभ्यां नमः। पंचमः सर्गः। सुकेशं धार्मिकं दृष्ट्वा वरलब्धं च राक्षसं ग्रामणीर्नाम गन्धर्वो विश्वावसु सुसंप्रभः तस्य देववती नाम द्वितीया श्रीरिवात्मजा त्रिषु लोकेषु विख्याता रूपयौवनशालिनी तां सुकेशाय धर्मात्मा ददौ रक्षः श्रियं यथा वरदानकृतैश्वर्यं सा तं प्राप्य पतिं प्रियम् आसीत् देववती तुष्टा धनं प्राप्येव निर्धनः सतया न संयुक्तो रराज रजनीचरः अंजनादभिनिष्क्रान्तः करेण्वेव महागजः ततः काले सुकेशस्तु जनयामास राघव तीन् पुत्रान् जनयामास त्रेताग्निसमविग्रहान् माल्यवन्तं सुमालिं च मालिं च बलिनाम्बरम् त्रिनेत्रसमान् पुत्रान् राक्षसान् राक्षसाधिपः त्रयो लोका इवाव्यग्राः स्थितास्त्रय इवाग्रयः
त्रयो मन्त्रा इवत्युग्रास्त्रयो घोरा इव मयाः त्रयः सुकेशस्य सुतास्त्रेताग्निसमतेजसः विवृद्धिमगमंस्तत्र व्याधयोपेक्षिता इव वरप्राप्तिं पितुस्ते तु ज्ञात्वैश्वर्यं तपोबलात् तपस्तप्तुं गता मेरुं भ्रातरः निश्चयाः प्रगृह्णीयमान् घोरान् राक्षसान् नृपसत्तम विचेरुस्ते तपोघोरं सर्वभूतभयावयं वहम् सत्यार्जव समुपेतैस्तपोभिर्भुवि दुर्लभैः सन्तापयन्तस्त्रीन् लोकान् सदेवासुरमानुषान् ततो विभुः विभुश्चतुर्वक्त्रो विमानवरमाश्रितः सुकेशपुत्रानामन्त्रे वरदो अस्मीत्यभाषत् ब्रह्माणं वरदं ज्ञात्वा सेन्द्रैर्देवगणैर्वृतम् ऊचुः प्राञ्जलयः सर्वे वेपमाना इव द्रुमाः तपसा आराधितो देव यदि नो दिशसे वरम् अजेयाः शत्रुहन्तारस्तथैव चिरजीवनः प्रभविष्णवो भावामेति परस्परमनुव्रताः एवं भविष्यथेत्युक्त्वा सुकेशतनयान् विभुः स ययौ ब्रह्मलोकाय ब्रह्मणवत्सलः वरं लब्ध्वा तु ते सर्वे रात्रिचरास्तथा तदा सुरासुरान् प्रबाधन्ते वरदानसुनिर्भयाः तैर्बाध्यमानस्त्रिदशाः सरसिसङ्घासचारणाः त्रातारं नाधिगच्छन्ति निरयस्था यथा नराः अथ ते विश्वकर्माणं शिल्पिनां वरमव्ययम् ऊचुः समेत्य संहृष्टा राक्षसा रघुसत्तमा ओजस्तेजो बलवतां महतामात्मतेजसा ग्रहकर्ता भवानेश देवानां हृदयेप्सितम् अस्माकमपि तावत् तं ग्रहं कुरु महामते हिमवन्तमुपाश्रित्य मेरुं मन्दरमेव वा महेश्वरग्रहप्रख्यं ग्रहं नः क्रियतां महत् विश्वकर्मा ततस्तेषां राक्षसानां महाभुजः निवासं कथयामास शक्रस्येवामरावतीं दक्षिणस्योदधेस्तीरे त्रिकुटो नाम पर्वतः सुवेल इति चाप्यन्यो द्वितीयो राक्षसेश्वरः शिखरे तस्य शैलस्य मध्यमे अम्बुध सन्निभे शकुनैरपि दुष्प्राप्ये टङ्कञ्छिन्न चतुर्दशी त्रिंशद्योजनविस्तीर्णा शतयोजनमायता स्वर्णप्राकारसंविता हेमतोरणसंवृता मया लङ्केति नगरी शक्रागृप्तेन निर्मिता तस्यां वसत दुर्धर्षां यूयं राक्षसपुङ्गवाः अमरावतीं समासाद्य सेन्द्रा इव दिवौकशः
लङ्कादुर्गं समासाद्य राक्षसैर्बहुभिर्व्रताः भविष्यथ दुराधर्षाः शत्रूणां शत्रुसूदनाः। विश्वकर्मवचः श्रुत्वा ततस्ते राक्षसोत्तमाः सहस्रानुचरा भूत्वा गत्वा तामवसन् पुरीम् द्रोणप्राकारपरीखां हैमैर्ग्रहशतैर्व्रतां लङ्कामवाप्य ते हृष्टा न्यवसन् रजनीचरा। एतस्मिन्नेव काले तु यथा कामं च राघव नर्मदा नाम गन्धर्वी बभूव रघुनन्दन। तस्याः कन्यात्रयं ह्यासीत् श्रीकीर्तिसमुद्गतिः ज्येष्ठक्रमेण स तेषां राक्षसानां राक्षसी कन्यास्ताः प्रददौ हृष्टाः पूर्णचन्द्रनिभाननाः त्रयाणां राक्षसेन्द्राणां त्रिस्रो गन्धर्वकन्यकाः दत्ता मात्रा महाभागा नक्षत्रे भगदैवते। कृतदारास्तु ते राम सुकेशतनयास्तदा चिक्रीडुः सह भार्याभिरप्सरोभिरिवामराः ततो माल्यवतो भार्या सुन्दरी नाम सुन्दरी स तस्यां जनयामास यद्पत्यं निबोधयत् वज्रमुष्टिर्विरूपाक्षो दुर्मुखश्चैव राक्षसः सुप्तघ्नो यज्ञकोपश्च मत्तौ तथैव च अनला चाभवत् कन्या सुन्दर्यां रामसुन्दरी सुमालिनो अपि भार्या आसीत् पूर्णचन्द्रनिभानना नाम्ना केतुमती राम प्राणेभ्यो अभिगरीयसी सुमाली जनयामास यद्पत्यं निशाचरः केतुमत्यां महाराज तन्निबोधानुपूर्वशः प्रहस्तो अकम्पनश्चैव विकटः कालिकामुखः धूम्राक्षश्चैव दण्डश्च सुपार्श्वश्च महाबलः संह्रादिः प्रघसश्चैव भासकर्णश्च राक्षसः राकापुष्पोत्कटा चैव कैकसी च शुचिस्मिताः कुम्भीनसी च इत्येते सुमालेः प्रसवा स्मृताः मालेस्तु वसुधा नाम गन्धर्वी रूपशालिनी भार्यासीत् पद्मपत्राक्षी स्वक्षी यक्षीवरोपमा सुमालेरनुजस्तस्यां जनयामास यत्प्रभो अपत्यं कथ्यमानं तु मया त्वं शृणु राघव अनलश्चानिलश्चैव हरः सम्पत्तिरेव च एते विभीषणामात्या मालेयास्ते निशाचरः ततस्तु ते राक्षसपुङ्गवास्त्रयो निशाचरैः पुत्रशतैश्च संवृताः सुरान् सहेन्द्रानृसिनागयक्षान् बबाधिरेतान् बहुवीर्यदर्पिताः जगत्भ्रमन्तो अनिलवत्तुरा सदा रणेषु मृत्युप्रतिमान् तेजसः वरप्रदानादपि गर्विता भृशं क्रतुक्रियाणं प्रशमङ्कराः सदा। इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे 5मः सर्गः।